ॐ भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं शिवे। कर्तुराज्ञया प्राप्यते फलं कर्म किं परं कर्म तज्जडं कृतिमहो दधौ पतनकारणं फलमशाश्वतं गतिनिरोधकम् ईश्वरार्पितं नीच्छया कृतं चित्तशोधकं मुक्तिसाधकं कायवाङ्मनः कार्यमुत्तमं पूजनं जप चिन्तनं क्रमात् जगतैषधीयुक्तसेवनम् अष्टमूर्तिभृद्देवपूजनम् उत्तमस्तवादुच्चमन्दतः चित्तजं जप ध्यानमुत्तमम् आज्यधारया स्रोतसा समं सरलचिन्तनं विरलतः परं भेदभावनात् सोऽहमित्यसौ भावनाभिदा पावनीमता भावशून्यसद्भावसुस्थितिः भावनाबलात् भक्तिरुत्तमा हृत्स्थले मनः स्वस्थता क्रिया भक्तियोगबोधाश्च निश्चितम् वायुरोधनाल्लीयते मनः जालपक्षिवद्रोधसाधनं चित्तवायवश्चित्क्रियायुताः शाखयोर्द्वयी शक्तिमूलका लयविनाशने उभयरोधने लयगतं पुनर्भवति नो मृतं प्राणबन्धनाल्लीनमानसम् एकचिन्तनान्नाशमेत्यदः नष्टमानसोत्कृष्टयोगिनः कृत्स्यमस्ति किं स्वस्तितिं यतः दृश्यवारितं चित्तमात्मनः चित्वदर्शनं तत्त्वदर्शनं मानसं तु किं मार्गणे कृते नैव मानसं मार्गार्जवात् वृत्तयस्त्वहं वृत्तिमाश्रिताः वृत्तयो मनो विद्यहं मनः अहमयं कुतो भवति चिन्वतः ऐपतत्यहं निजविचारणम् अहमिनाशभाज्यहमहन्तया स्फुरति हृत्स्वयं परमपूर्णसत् इदमहं पदाभिख्यमन्वहम् अहमिलीनकेऽप्यलयसत्तया विग्रहेन्द्रिय प्राणधीतमः नाहमेकसत्तज्जडं ह्यसत् सत्त्वभासिका चित्त्ववेतरा सत्तया हि चित्तया ह्यहम् ईशजीवयोर्वेषधीभिदा सत्स्वभावतो वस्तु केवलम् वेषहानतः स्वात्मदर्शनम् ईशदर्शनं स्वात्मरूपतः आत्मसंस्थितिः स्वात्मदर्शनम् आत्मनिर्द्वयादात्मनिष्ठता ज्ञानवर्जिता ज्ञानहीन चेत् ज्ञानमस्ति किं ज्ञातुमन्तरम् किं स्वरूपमेत्यात्मदर्शने अव्यया भवा पूर्णचित्सुखं बन्धमुक्त्यतीतं परं सुखं विन्दतीह जीवस्तु दैविकः अहमपेतकं निजविभानकं महदिदन्तपोरमनवागियम् अज्ञानाद्विस्मृतेर्भ्रान्त्या यन्यूनमधिकं कृतं
तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरी।